दशमस्कन्धः अथ चतुर्विंशोऽध्यायः 24th chapter from श्लोका 13 श्रीभगवानुवाच कर्मणा जायते जन्तुः कर्मणैव विलीयते दुःखं भयं क्षेमम् अनैव अभिपद्यते श्रीभगवानुवाच कर्मणा जायते जन्तुः कर्मणैव विलीयते सुखं दुःखं भयं क्षेमम् कर्मणैव अभिपद्यते ईश्वरः कश्चित् अस्ति चेदीश्वरः कश्चित् सर्वोऽपि अन्यकर्मणाम् तारं भजते सोऽपि अकर्तुः प्रभुर्हि सः अस्ति चेदीश्वरः कश्चित् फलरूपे अन्यकर्मणाम् कर्तारं भजते सोऽपि न ह्यकर्तुः प्रभुर्हि सः किम् इन्द्रेणेह भूतानाम् सकर्मानुवर्तिनाम् तेन अन्यथा कर्तुम् भावविहितं नृणाम् अपतन्त्रो हि जनः भावम् अनुवर्तते भावस्तमिदं सर्वम् देवासुरमानुषम् स्वभावतन्त्रो हि जनः स्वभावम् अनुवर्तते स्वभावस्थमिदं सर्वम् स देवासुरमानुषम् आप्य उत्सृजति कर्मणा मित्रम् उदासीनः कर्मैव गुरुः ईश्वरः सम्पूजयेत् कर्म तस्मात् सम्पूजयेत् कर्म भागस्तः स्वकर्मकृत् स्वभावस्थः
दैवतम् देवास्य हि दैवतम् तदेवास्य हि दैवतम् तस्मात् सम्पूजयेत् कर्म स्वभावस्था स्वकर्मकृत् अञ्जसा येन वर्तेत तदेवास्य हि दैवतम् आजीव्यैकतरं भावम् आजीवैकतरं भावम् आजीवैकतरं भावम् स्वन्यम् उपजीवते स्वन्यम् उपजीवते यस्त्वन्यम् उपजीवते तस्माद् विन्दते क्षेमम् तस्मात् विन्दते क्षेमम् तस्मात् विन्दते क्षेमम् तारम् नार्यसति यथा तारं नार्यसति यथा तारं नार्यसति यथा आजीवैकतरं भावम् यस्त्वन्यम् उपजीवते न तस्मात् विन्दते क्षेमम् तारं नार्यसति यथा एतद्ब्रह्मणा विप्रः ब्रह्मणा विप्रः ब्रह्मणा विप्रः अजन्यो रक्षया भुवः राजन्यो रक्षया भुवः राजन्यो रक्षया भुवः यस्तु वार्तया जीवेत् ईशस्तु वार्तया जीवेत् ईशस्तु वार्तया जीवेत् शूद्रस्तु द्विजसेवया द्विजसेवया शूद्रस्तु द्विजसेवया वर्तेत ब्रह्मणा विप्रः राजन्यो रक्षया भुवः वैश्यस्तु वार्तया जीवेत् शूद्रस्तु द्विजसेवया वाणिज्यगोरक्षा शिवानिज्यगो रक्षा शिवानिज्यगो रक्षा इदं तुर्यमुच्यते कुसीदं तुर्यमुच्यते कुसीदं तुर्यमुच्यते आज्ञा चतुर्विधा तत्र वार्ता चतुर्विधा तत्र वार्ता चतुर्विधा तत्र यं गोवृत्तयः अनिशम् गोवृत्तयः अनिशम् अयं गोवृत्तयः अनिशम् कृषिवाणिज्यगो रक्षा कुसीदं तुर्यमुच्यते वार्ता चतुर्विधा तत्र अयं गोवृत्तयः अनिशम् तत्त्वं रजस्तम इति सत्त्वं रजस्तमैति उत्पद्यन्त हेतवः इत्युत्पद्यन्त हेतवः इत्युत्पद्यन्त हेतवः तथा उत्पद्यते विश्वम् तथा उत्पद्यते विश्वम् तथा उत्पद्यते विश्वम् अन्योन्यं विविधं जगत् अन्योन्यं विविधं जगत् अन्योन्यं विविधं जगत् सत्त्वं रजस्तम इति इत्युत्पद्यन्त हेतवः रजसा उत्पद्यते विश्वम् अन्योन्यं विविधं जगत् सा चोदिता मेघा रजसा चोदिता मेघा रजसा चोदिता मेघा शम्भूनि सर्वतः वर्षन्त्यं भूमि सर्वतः वर्षन्त्यं भूमि सर्वतः आहतैरेव सिद्ध्यन्ति प्रजाः तैरेव सिद्ध्यन्ति प्रजाः तैरेव सिद्ध्यन्ति महेन्द्र किं करिष्यति महेन्द्र किं करिष्यति महेन्द्र किं करिष्यति रजसा चोदिता मेघा वर्षन्त्यं भूमि सर्वतः प्रजाः तैरेव सिद्ध्यन्ति महेन्द्र किं करिष्यति नः पुरो जनपदा नः पुरो जनपदा नः पुरो जनपदा ग्रामानगृहा वयम् ग्रामानगृहा वयम्
मनोगसस्ताद नित्यं मनोगसस्ताद शैलनिवासिनः शैलनिवासिनः वनशैलनिवासिनः नम्बुरो जनपदां भद्रामानगृहावयं नित्यं मनोगसस्ताद वनशैलनिवासिनः तवां ब्राह्मणानां तस्मात् त्वां ब्राह्मणानां केश्च आरभ्यतां मखः अद्वेष्टारभ्यतां मखः अद्वेष्टारभ्यतां मखः प्रयागसंभाराः यागसंभाराः यन्त्रयागसंभाराः किरयं साध्यतां मखः विरयं साध्यतां मखः विरयं साध्यतां मखः तस्मात् त्वां ब्राह्मणानां अद्वेष्टारभ्यतां मखः यतीन्द्रयागसंभाराः विरयं साध्यतां मखः यन्तां विविधा पाकाः पच्यन्तां विविधाः पाकाः पच्यन्तां विविधाः पाकाः पान्ता पायसादयः सुपान्ताः पायसादयः सुपान्ताः पायसादयः याव आपूपशस्कुल्यः याव आपूषस्कुल्यः याव अपूपशस्कुल्यः याव अपूपशस्कुल्यः याव अपूपशस्कुल्यः मदोहश्च गृह्यताम् सर्वतोहश्च गृह्यताम् सर्वतोहश्च गृह्यताम् पच्यन्तां विविधाः पाकाः सुपान्ताः पायसादयः सय्यापूपशस्कुल्यः सर्वतोहश्च गृह्यताम् पूयन्तामग्नयः सम्यग् पूयन्तामग्नयः सम्यक् पूयन्तामग्नयः सम्यक् श्रीब्रह्मवादिभिः ब्राह्मणैः ब्रह्मवादिभिः ब्राह्मणैः ब्रह्मवादिभिः अन्नं बहुविधं तेभ्यो अन्नं बहुविधं तेभ्यो अन्नं बहुविधं तेभ्यो यम्बो धेनुदक्षिणाः धेनुदक्षिणाः देयम्बो धेनुदक्षिणाः पूयन्तामग्नयः सम्यक् ब्राह्मणैः ब्रह्मवादिभिः अन्नं बहुविधं तेभ्यो देयम्बो धेनुदक्षिणाः येभ्यश्चाश्वचण्डाळ अन्येभ्यश्चाश्वचण्डाल अन्येभ्यश्चाश्वचण्डाल तेभ्यो यथार्हतः तेभ्यो यथार्हतः पतितेभ्यो यथार्हतः पञ्च गवां दत्त्वा यवसं च गवां दत्त्वा यवसं च गवां दत्त्वा दीयतां बलिः दीयतां बलिः विरये दीयतां बलिः अन्येभ्यश्चाश्वचण्डाल पतितेभ्यो यथार्हतः यवसं च गवां दत्त्वा विरये दीयतां बलिः अलङ्कृता भुक्तवन्तः अलङ्कृता भुक्तवन्तः स्वलङ्कृता भुक्तवन्तः चित्ता सुवाससः स्वलिप्ता सुवाससः स्वलिप्ता सुवाससः दक्षिणं च कुरुत दक्षिणं च कुरुत प्रदक्षिणं च कुरुत विप्रानलपर्वतं पर्वतान् विप्राणलपर्वतान् स्वलङ्कृता भुक्तवन्तः स्वलिप्ता सुवाससः प्रदक्षिणं च कुरुत ओ विप्राणलपर्वतान् मम मतं तात एवं मम
तन्ममतं तात तां यदि रोचते तां यदि रोचते क्रियतां यदि रोचते अयं गो ब्राह्मण अद्रीणाम् अयं गो ब्राह्मण अद्रीणाम् अयं गो ब्राह्मण अद्रीणाम् यं च दयितो मखः यं च दयितो मखः नाह्यं च दयितो मखः एकं मम मतं तात प्रियतां यदि रोचते अयं गो ब्राह्मण अद्रीणाम् मह्यं च दयितो मखः शुक उवाच उवाच श्रीशुक उवाच आत्मना भगवता कालात्मना भगवता कालात्मना भगवता दर्पं जिघांसता शत्रुदर्पं जिघांसता शत्रुदर्पं जिघांसता तं निशम्य नन्दाध्याः प्रोक्तं निशम्य नन्दाद्याः प्रोक्तं निशम्य नन्दाद्याः स्वगृह्णन्त तत्त्वचः गृह्णन्त तद्वचः सात्वगृह्णन्त तद्वचः श्रीशुक उवाच कालात्मना भगवता शत्रुदर्पं जिघांसता प्रोक्तं निशम्य नन्दाद्याः सात्वगृह्णन्त तद्वचः आचव्यदधुः सर्वम् व्यदधुः सर्वं तथा च व्यदधुः सर्वं मधुसूदनः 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 गृहीत्वा स्वस्त्ययनम् आचयित्वा स्वस्त्ययनम् आचयित्वा स्वस्त्ययनम् द्रव्येण गिरिद्विजान् द्रव्येण गिरिद्विजान् तद्द्रव्येण गिरिद्विजान् तथा च व्यदधुः सर्वं यथा मधुसूदनः आचयित्वा स्वस्त्ययनम् तद्द्रव्येण गिरिद्विजान् बलीन् सर्वा उपहृत्य सर्वान् उपहृत्य बलीन् सर्वान् तायवसं गवाम् उपहृत्य बलीन् सर्वान् अधृतायवसं गवाम् उपहृत्य बलीन् सर्वान् धनानि पुरस्कृत्य गोधनानि पुरस्कृत्य गोधनानि पुरस्कृत्य चक्रुः प्रदक्षिणम् चक्रप्रदक्षिणम् गिरिचक्रप्रदक्षिणम् उपहृत्य बलीन् सर्वान् गोधनानि पुरस्कृत्य गिरिचक्रप्रदक्षिणम् नांसि अनडुद्युक्तानि अनांसि अनडुद्युक्तानि अनांसि अनडुद्युक्तानि चारुह्यस्वलङ्कृताः यश्च कृष्णवीर्याणि आयन्त्यः सद्विजाशिषः कृष्णवीर्याणि कायन्त्यः सद्विजाशिषः अन्यतमं रूपम् कृष्णस्तो अन्यतमं रूपम् कृष्णस्तो अन्यतमं रूपम् विश्रम्भणं गतः विश्रम्भणं गतः विश्रम्भणं गतः शीलोऽस्मीति ब्रुवन् भूरि श्रीयोऽस्मीति ब्रुवन् भूरि श्रीयोऽस्मीति ब्रुवन् भूरि परिमाददद्बृहद्वपुः कृष्णस्तो अन्यतमं रूपम् विश्रम्भणं गतः श्रीयोऽस्मीति
प्रजजनैः नमो प्रजजनेः तस्मै नमो प्रजजनेः सचक्रे आत्मना आत्मने चक्रे आत्मना आत्मने सहचक्रे आत्मना आत्मने पश्यत शैलोऽसौ अवोपश्यत शैलोऽसौ अवोपश्यत शैलोऽसौ गोपीनः अनुग्रहं व्यधात् गोपीनः अनुग्रहं व्यधात् गोपीनः अनुग्रहं व्यधात् तस्मै नमो प्रजजनेः सहचक्रे आत्मना आत्मने अवोपश्यत शैलोऽसौ गोपीनः अनुग्रहं व्यधात् सोमजानतो मत्या यशोवजानतो मर्त्याम् यशोवजानतो मर्त्याम् रूपी वनौकसः कामरूपी वनौकसः कामरूपी वनौकसः यस्मै नमस्यामः नित्यस्मै नमस्यामः अन्तिष्यस्मै नमस्यामः मणे आत्मनो गवाम् गणे आत्मनो गवाम् शर्मणे आत्मनो गवाम् यशोवजानतो मर्त्याम् कामरूपी वनौकसः अन्तिष्यस्मै नमस्यामः शर्मणे आत्मनो गवाम् अद्रिगोद्विजमखम् इति अद्रिगोद्विजमखम् अद्रिगोद्विजमखम् इति अद्रिगोद्विजमखम् वासुदेवः प्रणोदिताः वासुदेव प्रणोदिताः वासुदेव प्रणोदिताः विधायते गोपाः यथा विधायते गोपाः यथा विधायते गोपाः कृष्णाव्रजं ययुः कृष्णाव्रजं ययुः सा कृष्णाव्रजं ययुः इति अद्रिगोद्विजमखम् वासुदेव प्रणोदिताः यथा विधायते गोपाः सा कृष्णाव्रजं ययुः श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे संहितायां पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्विंशोऽध्यायः पूर्वार्धे चतुर्विंशोऽध्यायः पूर्वार्धे